श्रीमन्नारायणीयं दशकं 31 प्रीत्या दैत्यस्तव धनुमहः प्रेक्षणात् सर्वतापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भुवनमवने वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशं मां त्रिपदमिह किं याचसे बालिचस्त्वं सर्वां भूमिं पृणुकिममुनेत् यालपत्वां स दृप्यन् यस्माद्धर्पात् त्रिपदपरिपूर्त यक्षमक्षेपवाधान् पन्तञ्चासा भगमदतधर् कोऽपि घाटोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येति इत्युक्तेऽस्मिन् वरद भवते धातुकामे ततोऽयं दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं मामाधेयं हरिरयमिति व्यक्तमेव बभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम् एव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तभात्याय तुभ्यं चित्रं चित्रं सकलमपि सः प्रार्पयत्तोय पूर्वम् निस्सन्देहं दितिकुलपदौ त्वय्य शेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामरा पुष्पवर्षं दिव्यं रूपं तव च तदितं पश्यतां विश्वभाजाम् उच्चैरुच्चैर्वृद तवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितोयैरसि च तबुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहु ननृते केचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेधैर्भवधनुशरैः सङ्घता पङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेतपातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः तार्तीईकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्ववीत्वाम् दर्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत् पञ्च पश्चात् मत्सायुज्यं भज च पुनरिति अन्वगृह्णा बलिं तं विप्रैः सन्तानितमकवरः पाहि वातालयेश श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटानिक्करे भगवति अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरो भगवन् नमस्ते
సర్వత్ర గోవిందనామ సంకీర్తనం గోవింద గోవింద.